दुरभ्यासः। यदि सस्यमेव न अवनमति तर्हि वृक्षरूपेण वर्धनानन्तरम् अवनमयितुं शक्येत किम्? लक्ष्मीपुरग्रामे रामः इति कश्चन कृषकः आसीत्। सः बहु मितव्ययी। बालाः भोजनसमये स्थालिकायाम् आहारं त्यजन्ति चेत् सः तान् ताडयति, निन्दयति च। अपि च घण्टां यावत् तान् बोधयति स्म अन्नस्य विषये। तथैव पत्नीं सीताम् अपि वदति यत् बालेभ्यः अधिकं मा परिवेषयतु इति। किन्तु तस्याः अभिप्राये पतिः महान् कृपणः। सा बालान् एव प्रोत्साहयन्ती पतिं वदति यत् वयं किं दरिद्राः, एकैकस्य पुलाकस्य अपि गणनां कर्तुम् अन्नं सुवर्णं तु न, यतः किञ्चिदपि व्यर्थं न भवेत् इति वक्तुम् इति। किन्तु रामस्य अभिप्रायः तु यः मितव्ययं करोति, किमपि वस्तु व्यर्थं न करोति, सः एव बुद्धिमान् इति। पत्नीपुत्राणाम् अभ्यासं समीकर्तुं सः एकम् उपायम् अकरोत्। सः एकस्मिन् गुरुवासरे पत्नीम् आहूय उक्तवान्, श्वः वयम् अन्नपूर्णेश्वरी मन्दिरं गच्छाम। नेतुम् उपहारः सज्जीकरोतु। देव्याः दर्शनानन्तरं तत्रैव उपहारं स्वीकृत्य प्रत्यागच्छामः इति। सीता पत्युः वचनेन सन्तुष्टा। परेत्यवि प्रातः एव मधुरं तथा भक्ष्यं द्वयमपि कृत्वा पत्युः हस्ते दत्तवती। सर्वे मन्दिरं गतवन्तः। अन्नपूर्णेश्वरी देवी मन्दिरं पर्वतस्य उपरि आसीत् इति कारणतः सीता तत्र तत्र उपविश्य सावधानेन मन्दिरं प्राप्तवती। बालाः पतिः च धावन्तः शीघ्रमेव आरोहणं कृतवन्तः। शुक्रवासरः इति कारणतः महान् सम्मर्दः आसीत्, अतः दर्शनार्थमेव महान् समयः अतीतः। दर्शनं समाप्य आगमनसमये सीता तथा बालाश्च श्रान्ताः, बुभुक्षिताः च। चलितुमपि ते न शक्ताः। अतः मार्गे कस्यचित् तटाकस्य समीपे सीता वदत्, अत्र किञ्चित् उपविश्य उपाहारं स्वीकुर्मः। बालाः बुभुक्षिताः, श्रान्ताः च स्यूततः उपाहारपात्रां निष्कासयतु इति। रामः स्यूते हस्तम् आलोडयन् अवदत्, अहो सर्वं नष्टम्। पूजोपकरणं यत्र वयं स्वीकृतवन्तः तत्रैव तत्पात्रं स्थापितम् इति मन्ये। इदानीं वयं बुभुक्षिताः एव गृहं प्रति गच्छामः इति। सीता क्रोधेन पतिं निन्दन्ती श्रान्ता बुभुक्षया पीडिता च गृहम् आगतवती। शीघ्रं बालेभ्यः किमपि कृत्वा दातव्यमिति पाकशालायां प्रविष्टवती। पाककरणम् अनन्तरं भवतु, इदानीं बुभुक्षिता अस्ति, किमपि खादतु, बालान् अपि आह्वयतु इति वदन् रामः स्यूततः उपाहारपात्रं निष्कासितवान्। सीता आहारस्य पात्रं दृष्ट्वा आश्चर्यचकिता, खिन्ना च। खेदेन पतिम् उक्तवती, कीदृशं कठिनं हृदयं भवतः, बालान् उद्देशपूर्वकम् एव पीडितवान् इति। रामः तया उक्तं सर्वं मौनेन श्रुतवान्। बालाः उपाहारं यदा समापितवन्तः तदा रामः पत्नीम् उक्तवान्, इदानीं भवती बालानां स्थालिकाः पश्यतु, अद्य एकं पुलाकमपि ते न त्यक्तवन्तः इति। सीता तद्दृष्ट्वा विस्मिता, तत्र एकः अपि पुलाकः न आसीत्, स्थालिकाः क्षालिताः इव आसन्। तदा रामः, यथा धनस्य महत्त्वं दरिद्रः जानाति तथैव अन्नस्य महत्त्वं बुभुक्षितः एव जानाति। एतत् पाठयितुमेव मया एवं कृतम्। बालानां दुराभ्यासः बाल्ये एव दूरीकरणीयः। यदि सस्यमेव न अवनमति तर्हि वृक्षरूपेण वर्धनानन्तरम् अवनमयितुं शक्येत किम् इति उक्तवान्। सीता तद्दिनारभ्य बालेभ्यः किञ्चित् एव परिवेशयति। बालाः पृच्छन्ति चेत् किञ्चित् किञ्चित् ददाति। अनेन बालाः आहारं व्यर्थं न कुर्वन्ति स्म। सीता अपि मितव्ययस्य महत्त्वं ज्ञातवती। लेखकः अरविन्दः।